श्रुतिस्मृति पुराणानाम् आलयम् करुणालयम् नमामि भगवत्पाद शंकरम् लोकशंकरम्। अपार करुणा सिंधुं ज्ञानदं शांतरूपिणं श्रीचंद्रशेखर गुरुं प्रणमामि मुदान्वहम्। प्रमाणाय विष्णोरमित तेजसे आद्याय सर्ववेदानां ऋग्वेदाय नमो नमः। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। अग्निमीळेऽग्निमग्निमीळे पुरोहितं पुरोहितमीळेऽग्निमग्निमीळे पुरोहितम् ईळे पुरोहितं पुरोहितमीळ ईळे पुरोहितं यज्ञस्य यज्ञस्य पुरोहितमीळ ईळे पुरोहितं यज्ञस्य पुरोहितं यज्ञस्य यज्ञस्य पुरोहितं पुरोहितं यज्ञस्य देवं देवं यज्ञस्य पुरोहितं पुरोहितं यज्ञस्य देवम् पुरोहितमिति पुरहाहितम् यज्ञस्य देवं देवं यज्ञस्य यज्ञस्य देवमृत्विजा मृत्विजं देवं यज्ञस्य यज्ञस्य देवमृत्विजम् देवमृत्विजा मृत्विजं देवं देवमृत्विजम् ऋत्विजमित्युत्विजम् होतारं रत्नधातामं रत्नधातामं होतारं होतारं रत्नधातामं रत्नधाताममिति रत्नधातामम् अग्निः पूर्वेभिः पूर्वेभिरग्निरग्निः पूर्वेभिरऋषिभिरऋषिभिः पूर्वेभिरग्निरग्निः पूर्वेभिरऋषिभिः पूर्वेभिरऋषिभिरऋषिभिः पूर्वेभिः पूर्वेभिरऋषिभिरीड्य ईड्य ऋषिभिः पूर्वेभिः पूर्वेभिरऋषिभिरीड्याः ऋषिभिरीड्य ईड्य ऋषिभिरऋषिभिरीड्यो नूतानैर्नूतानैरीड्य ऋषिभिरऋषिभिरीड्यो नूतानैः ऋषिभिरित्रिषिभिः ईड्यो नूतानैर्नूतानैरीड्य ईड्यो नूतानैरुतोत नूतानैरीड्य ईड्यो नूतानैरुत नूतानैरुतोत नूतानैर्नूतानैरुत उतेत्युता सदेवान् देवान् स सदेवान् एहा देवान् स सदेवान् एह देवान् एहा देवान् देवान् एह वक्षति वक्षति हा देवान् देवान् एह वक्षति एह इह वक्षति वक्षति हेह वक्षति वक्षतीति वक्षति। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ। కూర్చోండి వస్తాను జపం చేయండి వస్తాను।